गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। इदानीं पूर्वस्मिन् पाठे पदार्थः नाम के तत्र केवलान्वयत्वं च न व्यक्तिम् इत्यादिकं किञ्चित् ज्ञातम्। इदानीम् अत्र पदार्थानां विभागक्रमः कथमस्ति इति किञ्चित् पश्यामः। अत्र उच्यते सप्तसु पदार्थेषु अन्तिमः अभावः इति। कथमासीत् इत्युक्तौ द्रव्यगुणकर्मसामान्यविशेषसमवायाभावास्सप्तपदार्थाः इत्युक्तौ। तत्र अन्तिमः पदार्थः कः इत्युक्तौ सः अभावः। अतः पूर्वभागिनः षट् पदार्थाः भावाः, तथा च वैशेषिकदर्शने भाव अभावभेदेन पदार्थाः विभक्ताः, तदनुरोधेन प्रकृतेपि उच्यते। तथा च द्रव्यगुणकर्मसामान्यविशेषसमवायाः भावपदार्थाः, अभावः तावत् अभावपदार्थः, भावभिन्नः पदार्थः भवति। भावेष्वपि तत्र न भावः अभावः इति, तथा च यः पदार्थः न विद्यते, अविद्यमानः पदार्थः यः अस्ति सः भवति अभावः इति। तत्रापि भावेष्वपि पुनः द्रव्यं प्रथमं परिगण्यते इति। भावपदार्थेष्वपि प्रथमं किमस्ति? द्रव्यमस्ति। किमर्थं द्रव्यमेव प्रथमं परिगणितम्? अन्ये पदार्थाः भावपदार्थाः कुतो न परिगणिताः इति चेत् तत्र कारणमुच्यते, यतः गुणादीनां पञ्चानाम् आश्रयः द्रव्यमेव। इदानीं गुणकर्मसामान्यविशेषसमवायाः इति अन्ये पदार्थास्सन्ति खलु, ते पदार्थाः कुत्र विद्यन्ते इत्युक्तौ किम् आश्रित्य तेषां स्वतः अवस्थानं नैव, नाम स्वातन्त्र्येण अवस्थानं तेषां न सम्भवति, किञ्चित् आश्रित्यैव गुणः वा भवतु, कर्म वा भवतु, सामान्यं नाम जातिर्वा भवतु, यत्किञ्चित् भवतु किञ्चित् आश्रित्यैव तिष्ठति। अतः सर्वेषां भावपदार्थानां द्रव्य अतिरिक्तानां भावपदार्थानाम् आश्रयः द्रव्यं भवति इत्यतः प्रथमं द्रव्यस्य परिगणनम्, अतः द्रव्यस्य प्राथम्यम्। द्वितीयं स्थानं गुणस्य। किमर्थं गुणस्य इति चेत् गुणः तावत् सर्वेषु द्रव्ये ध्वनिः न श्रूयते सम्यक्तया, नैव श्रूयते वा? मध्ये कट् भवति, मध्ये मध्ये कट् भवति। तत्र प्रायः तत्र कनेक्टिविटि क्लेशः स्यात् कदाचित्। तत्र द्वितीयं स्थानं कस्य इत्युक्तौ गुणस्य द्वितीयं स्थानमस्ति। गुणस्य किमर्थं द्वितीयं स्थानम् इति चेत् गुणः सर्वेषु द्रव्येषु भवति, सर्वेषु नाम नवद्रव्येष्वपि, पृथिव्यप् तेजो वायुवाकाशकाल दिदात्ममनस्सु नवस्वपि द्रव्येषु गुणः विद्यते, कश्चिद् यः कश्चिद् गुणः तत्र भवति। अतः द्रव्यस्य उत्तरं गुणस्य परिगणनं, गुणरहितं तावद् द्रव्यमेव कुत्रापि न सम्भवति। गुणः नाम आङ्ग्लभाषायाम् आट्रिब्यूट् इति वक्तुं शक्यते। इदानीं रूपं, रसः इत्यादयः गुणाः, तथा च कलर्, टेस्ट् इत्यादिकं, तर्हि तत्सर्वं कुत्र अस्ति? द्रव्ये भवति। द्रव्यं कदापि गुणरहितं नैव भवति, स्वतन्त्रं किञ्चित् द्रव्यं गुणरहितम् इति कदापि न सम्भवति। अतः द्रव्यस्य अनन्तरं गुणस्य, अतः द्वितीयं स्थानं गुणस्य। क्रिया, तदुत्तरं तृतीयं किमस्ति? क्रिया। क्रिया किमाश्रित्य तिष्ठति? द्रव्यमाश्रित्य तिष्ठति। क्रिया द्रव्यमाश्रित्य तिष्ठति, अथापि सर्वेषु द्रव्येषु क्रिया न भवति। यथा वा सर्वेषु द्रव्येषु यः कश्चित् गुणः भवति, तथा सर्वेषु द्रव्येषु क्रिया इति तु नैव सम्भवति। किमर्थम् इति चेत् केचन कानिचित् द्रव्याणि द्रव्याणि इत्युच्यन्ते, नाम सर्वत्र विद्यमानानि द्रव्याणि। इदानीं सर्वत्र विद्यमानस्य क्रिया सम्भवति वा इत्युक्ते न सम्भवति। क्रिया प्रायः अस्माकं किमर्थम् अपेक्षते इत्युक्तौ एकस्मात् स्थानात् स्थानान्तरं गन्तुम् अस्माकं क्रिया अपेक्षते। अहम् इतः कलाशालातः गृहं मम गन्तुं क्रिया अपेक्षते,
किमर्थं यदा अहं कलाशालायाम् अस्मि तदा अहं गृहे नास्मि, यदा गृहे नास्मि तदा कलाशालायाम् अस्मि इत्येवं रीत्या भवति। अतः मम अवस्थितिः नाम स्थान स्थितिः सर्वत्र सर्वदा नैव सम्भवति, तत् शक्य न शक्यते। अतः मम क्रिया अपेक्षते, किन्तु आकाशः इति स्वीकुर्वन्तु उदाहरणं। आकाशः कुत्र अस्ति इत्युक्तौ सर्वत्र अस्ति, कुत्रचित् कश्चित् प्रदेशः आकाशरहितः इति वक्तुं शक्यते वा इत्युक्तौ तत् नैव शक्यते। अतः आकाशः सर्वत्र भवति, तर्हि सर्वत्र विद्यमानस्य आकाशस्य क्रिया अपेक्षते वा इति चेत् क्रिया नापेक्षते, अतः तत्र क्रिया न भवति। अतः गुणस्य अनन्तरं क्रिया, क्रिया यद्यपि द्रव्येषु विद्यते तथापि सर्वेषु द्रव्येषु न विद्यते इत्यतः क्रियायाः तृतीयं स्थानम्। इदमेव उच्यते, क्रिया द्रव्यमाश्रित्य तिष्ठति अथापि सर्वेषु द्रव्येषु क्रिया न भवति। आकाशः द्रव्यं परन्तु सः न चलति, किमर्थं न चलति सः, सः सर्वत्र अस्ति, आकाशरहितः प्रदेशः इति क्वापि न प्रसिद्ध्यते, अतः तत्र क्रिया न विद्यते। तस्मात् क्रिया तृतीयकक्ष्यां प्रविशति एव गुणस्य अनन्तरं क्रियायाः तत्र स्थानं दत्तम्। अवगम्यते वा? इदानीं तदुत्तरं चतुर्थं, चतुर्थः पदार्थः कः इत्युक्तौ सामान्यं, द्रव्यगुणकर्मसामान्यम्। इदानीं सामान्यम् इति शब्दस्य अर्थः कः इति चेदुच्यते समानानां भावः सामान्यम्, नाम समानेषु वस्तुषु विद्यमानः धर्मः सामान्यं, जातिरित्यपि अस्य नामान्तरमस्ति। यथा इदानीम् अत्र उच्यते उदाहरणार्थं मनुष्येषु मनुष्यत्वं, गोषु गोत्वम् इत्यादि, नाम मनुष्येषु सर्वेषु अपि अनुगतः धर्मः कः? मनुष्यत्वं। तद्वदेव गोषु सर्वत्र, सर्वेषु नाम जगतीतले विद्यमानेषु गोषु सर्वत्रापि विद्यमानः एकः अनुगतः धर्मः कः? गोत्वम्। एवमेव घटेषु सर्वेषु विद्यमानः अनुगतः धर्मः कः इत्युक्तौ घटत्वम्। इत्यतः एते तावत् सामान्यशब्देन एतेषां तत्र परिगणना क्रियते शास्त्रे। सामान्यम् एव जातिः इति शब्देनापि उच्यते, बहुत्र जातिशब्दः एव प्रयुज्यते सामान्ये, नाम गोत्वं जातिः, मनुष्यत्वं जातिः, घटत्वं जातिः, पटत्वं जातिः, इदं च सामान्यं नाम जातिः कुत्र विद्यते इति चेत् एतच्च सामान्यं द्रव्यगुणकर्मसु त्रिष्वपि विद्यते, द्रव्येषु गुणेषु कर्मसु एव, अन्यत्र नास्ति। द्रव्ये द्रव्यत्वं, गुणे गुणत्वं, कर्मणि कर्मत्वं, ततः अनन्तरेषु सामान्यादिषु सामान्यं नास्ति। सामान्यविशेषसमवायेषु अभावेपि अभावस्यापि परिगणनं कर्तव्यं, तथा च सामान्यविशेषसमवाय अभावानां सामान्यं नास्ति, अतः तत्र सामान्यं न विद्यते, किन्तु द्रव्येषु गुणेषु कर्मस्वेव सामान्यं विद्यते। अतः इदानीं चतुर्थस्य, तस्मात् सामान्यस्य तुरीयं स्थानं, तुरीयं नाम चतुर्थं स्थानम्। तदेव उच्यते सामान्यम् अनेकेषु अनुगतम् अनुवृत्तं, यथा गोत्वं नैकेषु गोषु, नैकेषु नाम अनेकेषु इत्यर्थः, अनेकेषु गोषु विद्यते, इत्थम् अनुवृत्तः धर्मः सामान्यं, तद्विरुद्धः धर्मः विशेषः। विरुद्धः नाम सामान्यं तावत् अनेकेषु अनुगततया विद्यमानः धर्मः इत्युक्ते, विरुद्धः नाम किम्? अनेकेषु न विद्यते, एकस्मिन्नेव विद्यते यः धर्मः, सः भवति विशेषः, सः एकमात्रवृत्तिर्धर्मः, अत एव सः व्यावृत्तः धर्मः इत्युच्यते। व्यावृत्तः नाम इतरेषु अविद्यमानः, तस्मात् तस्य नाम विशेषस्य सामान्यादनन्तरं प्रवेशः। इदानीं विशेषः नाम कः, कुत्र भवति इत्यादिकम् अग्रे स्पष्टीभविष्यति, इदानीं केवलं तस्य परिचयः क्रियते। अतः सामान्यस्य विशेषस्य कः भेदः इत्युक्तौ सामान्यम् एकः एव अस्ति,
सामान्यं तथापि एकमेव अस्ति सामान्यं तत् अनेकेषु विद्यते विशेषः अपि एकः एव अस्ति किन्तु सः एकस्मिन्नेव पदार्थे विद्यते इत्यतः सः विशेषः भवति अतः सामान्यस्य अनन्तरं विशेषस्य प्रवेशः कृतः इदानीम् अनन्तरं किमस्ति समवायः तद् तत् किमर्थं तस्य विषये उच्यते द्रव्ये गुणकर्मसामान्यविशेषाः भवन्ति इत्येतावत्पर्यन्तम् इदानीम् अस्माभिर्ज्ञातं किन्तु गुणकर्मसामान्यविशेषाणां द्रव्ये वृत्तित्वम् उच्यते नाम द्रव्ये विद्यन्ते इत्युक्तं केन सम्बन्धेन विद्यते इति ज्ञातव्यं खलु यथा इदानीं भूतले घटः विद्यते इति उच्यते भूतले घटः विद्यते नाम केन सम्बन्धेन विद्यते इत्युक्तौ किं वक्तव्यम् अस्माभिः उच्यते इत्युक्तौ समवायसम्बन्ध संयोगसम्बन्धेन विद्यते इत्युच्यते अथवा च भूतले घटः संयोगसम्बन्धेन विद्यते तद्वत् इदानीं द्रव्ये गुणः केन सम्बन्धेन विद्यते कर्म केन सम्बन्धेन विद्यते सामान्यं केन सम्बन्धेन विद्यते विशेषः केन सम्बन्धेन विद्यते इति चेत् समवायसम्बन्धेन तदेव उच्यते गुणादीनां द्रव्यैः सह सम्बन्धः समवायः गुणादयश्चत्वारः नाम गुण चत्वारः नाम गुणकर्मसामान्यविशेषाः द्रव्ये समवायसम्बन्धेन भवन्ति अतः भावेषु अन्तिमं स्थानं समवायस्य एते सर्वेपि भावपदार्थाः तेषां परिगणनानन्तरं सप्तमः अभावः परिकीर्तितः अतः अभावः कः इति अग्रे भविष्यति इदानीं पश्यन्तु अत्रैव चित्रम् अत्र सम्यगस्ति पदार्थाः द्वेधा विभक्ताः भावाः अभावाः इति पुनः भावपदार्थः अपि त्रेधा विभक्तः आश्रयः आश्रिताः सम्बन्धः इति आश्रयः नाम आधारः आधारः एतेषां सर्वेषां किमित्युक्तं द्रव्यम् अतः आश्रयस्य आश्रयविभागे द्रव्यस्य परिगणनम् आश्रिताः द्रव्यमाश्रित्य एव खलु गुणः कर्म सामान्यं विशेषश्च भवति अतः ते सर्वेपि आश्रिताः इत्यस्मिन् विभागे ते परिगणिताः इदानीम् आश्रयस्य आश्रितानाञ्च यः सम्बन्धः अस्ति सः सम्बन्धः कः सः सम्बन्धः समवायः इति समवायः सम्बन्धगणे प्रविष्टः इदानीं पुनः आश्रितानामपि पुनः विभागान्तरं सब् डिविजन् कृतं कथं सर्वद्रव्यसाधारणः नाम सर्वद्रव्येषु विद्यमानः कतिपयद्रव्येषु विद्यमानः द्रव्यादित्रये विद्यमानः इति एवं रूपेण तस्य परिगण विभागः कृतः इदानीं गुणाः सर्वेषु द्रव्येषु गुणाः विद्यन्ते इत्युक्तम् अतः सर्वद्रव्यसाधारणः साधारणः नाम विद्यमानः सर्वद्रव्येषु विद्यमानः गुणः कतिपयद्रव्यवृत्तिः कः कर्म विशेषश्च कर्म सर्वेषु द्रव्येषु न भवति इत्युक्तम् आकाशादौ कर्म न भवति एवं द्रव्यादित्रयवृत्ति तावत् द्रव्यगुणकर्मसु त्रिष्व एव विद्यमानः कः इत्युक्तौ सामान्यः इत्येवं रूपेण गुणकर्मसामान्यविशेषाणां पुनः त्रेधा विभागः अयं सम्यगस्ति इदं चित्रं सम्यग् अवलोकयन्तु अयं विभागः समीचीनः इत्थं सप्तपदार्थानां निरूपणे क्रमः अनुसृतः एतेषाम् एकैकानाम् एकैकस्यापि लक्षणं विभागश्च उत्तरत्र उच्यते तथा च एवं रूपेण सप्तापि पदार्थानां निरूपणं किमर्थं तत्र सप्तपदार्थानाम् एवमेव क्रमः किमर्थमस्ति इत्यादिकम् अत्र सम्यक् आचार्यैः अत्र प्रतिपादितं विद्यते तर्हि अवगतं वा अत्र संशयः अस्ति वा किमपि